प्यारे भक्तों, शनिदेव न्याय की दृष्टि से सदा ही जाने गए हैं। एकमात्र शनिदेव ही एक ऐसी शक्ति है जो हमेशा अपने बच्चों के साथ न्याय करते हैं। यदि आपके जीवन में दुखों का पहाड़ है या फिर शनिदेव द्वारा आपके कर्मों के अनुसार आपको 7.5 मिली है, तो ऐसी सभी चीज़ें शनिदेव द्वारा हमेशा के लिए समाप्त हो सकती हैं। किंतु उसके लिए आपको शनिदेव भगवान को प्रसन्न करना होगा। इसलिए आज हम आपको जो मंत्र सुनाने वाले हैं, इस मंत्र से शनिदेव बहुत शीघ्र प्रसन्न होते हैं। यह मंत्र मात्र 5 सेकंड का है, किंतु इस मंत्र के लाभ से आपके सभी दुख हमेशा के लिए समाप्त हो जाएंगे। बस आपको इस मंत्र को आज 108 बार जप करना है। 108 बार जप करते ही यह मंत्र सिद्ध होकर शनिदेव को प्रसन्न कर देगा और आपके जीवन भर के दुख हमेशा के लिए मिट जाएंगे। किंतु किसी कारण से यदि आप इस मंत्र का जाप करने में असमर्थ हैं, तो आप इस मंत्र को मात्र 108 बार अपने मोबाइल में लगाकर सुने। इस मंत्र को सुनने से भी आपको वही लाभ मिलेगा जो मंत्र को जप करने से मिलता है। तो चलिए इस मंत्र की शुरुआत करते हैं। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान,
अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु।
हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान्
अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु।
हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान्
अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु।
हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान्
अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु।
हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान्
अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु।
हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान् अनुशासनस्य कृपया मम सर्वान् दुःखान् समाप्तुं कुरु। हे शनैश्चर भगवान्
अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु। हे शनैश्चर भगवान्, अनुशासनस्य कृपया मम सर्वान् दुखान् समाप्तुं कुरु।